शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नं वदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य द्विरुदवक्त्राद्य पारिषद्य परस्सतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनितं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय सिद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरश्शान्तनवं पुनरेव्यबुभाषत युधिष्ठिरोवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्दं प्राप्नुयुर्मानवा शुभम् को धर्म सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात् श्रीभीष्मोवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चय नित्यं भक्त्या पुरुषो मव्ययं ध्यानस्तुवन्नमस्यंश्च यजमानतमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं सुवनित्यं सर्वदुःखादिको भवेत् ब्रह्मण्यं सर्वधर्माणां लोकानां कृत्यवर्तनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यः भक्त्या पुण्डरीकाक्षं स्तवेरर्चे नरः सदा परमं यो महत्तेजो परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यो परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्यक्तिरः यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते नाम सहस्रं मे शृणु पापभयापहं यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिनाम सहस्रस्य वेदव्यासो महामुनिः छन्दो निष्ठुप्तता देवो भगवान् देवकीसुता अमृतं शुद्ध्वो बीजं सप्तदेवकीनन्दनः त्रिसामाहृदं तस्य शान्तिर्विनियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपजित्यां तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णुदिव्यसहस्रनाममन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णुपरमात्मा श्रीमन्नारायणो देवता अमृतं शुद्धवो भानुरधिबीजम् देवकीनन्दन स्वस्तेति शक्तिः उद्भवक्षोभनो देव इति परमो मन्त्रः शङ्खपुरं नन्दकी चक्रीति कीलकं सुराङ्गदन्वागदाधर इत्यस्त्रं रत्नाङ्गपाणिक्षोभने इति नेत्रं सामसामकसामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनकाल इति दिग्बन्तः श्रीविश्वरूप इति ध्यानं श्रीमहाविष्णुप्रीत्यर्थे श्रीसहस्रनामजपे विनियोगः ध्यानं क्षीरोदन्वप्रदेशसुषुमनविलसत्सैकते मौक्तिकानां मानकुप्तसनस्तस्फटिकमणिनिभैर्मौक्तिकानां मण्डिताङ्गः शुभ्रैरभ्रैरतभ्रैर्विनुचितैर्मुक्तपीयूषवर्षैः आनन्देन पुण्यधरिणैर्नगदा शङ्खपाणिर्मुकुन्द भूपालो यस्य नाभिर्व्यूढसलिलचन्द्रसूर्यौ च नेत्रे कर्णवासः शिरोज्यो मुखमपि दहनो यस्य वास्तव्यमब्धिः अन्तस्तं यस्य विष्णुं सुरनरको भोगी गन्धर्वदैत्यैः चित्रं रं रं रते तं त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ
शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भयभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयभाषं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायवाक्षं विष्णुं वन्दे सर्वलोकैकनाथं नमः समस्तभूतानामादिभूताय बुभ्रते अनेकरूपरूपाय विष्णवे प्रविष्णवे शङ्खचक्रं सकिरीटकुण्डलं सपीतवसं सरस्वतीसेक्षणं सारवक्षलस्तौभिकस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजाताय हेमसिंहासनोपरि आसीनमाम्बुदश्यामं महाताक्यलकृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणीसत्यभामाभ्यां सहितं कृष्णमाश्रये। ॐ विश्वं विष्णुर्वसत्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मभूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञो च एव च योगो योगविदां नेतः प्रधानपुरुषेश्वरः नरसिंहः वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शिवस्तानुर्भूतादुर्निधिरव्ययः शम्भवो भावनो भर्ता प्रभवः प्रभु ईश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो दाता विधातदातरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभो मराप्रभु विश्वकर्मा मनुस्वस्तस्तविस्तस्तविरो द्रवः अग्राह्य शाश्वतः कृष्णो योगिदाक्षपुरोतनः प्रभुतस्थिरकुद्धाम पवित्रं मङ्गलं परम् ईशानः प्राणो ज्येष्ठशेषः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्शो कृतज्ञकृतिरात्मवान् सुरेशशरणं सर्वा विश्वरेता प्रजाभवः संवत्सरो व्यालप्रत्ययः सर्वरशनः अजः सर्वेश्वरः सिद्धसिद्धिः सर्वादिरुच्यतः विशाखपरमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमनः सत्यसमात्मसमितः समः अमोघपुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरो बभ्रू विश्वयोनिः शुचिश्रवाः अमृतशाश्वतस्तनूर्वरारोहो महातपाः सर्वविद्वानो विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंश्चतुर्भुजः व्राजिष्णुर्भोजनं भोक्तः सहिष्णुर्जगदाधिजः अनागो विजयो जितः विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघशुचिरुज्जितः अतीन्द्रसंग्रहः सर्गोद्धृतामानियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महादितिः अनिर्देश्य वपुर्विष्णु वीरो नन्दो धनञ्जयः महेश्वासो महीभर्त श्रीनिवासो सदाङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यगर्भः सुतपः पद्मनाभः प्रजापतिः अमृतसर्वऋक्सिंहः सन्दातः सन्धिमान् श्रियः अजो दुर्वासनशास्त्रः विश्रुतात्मा सुरारिः गुरुतमो धाम सत्यपराक्रमः निमिषो निमिषसृग्वी वाचस्पतिरुदारधीः अङ्गनिर्ग्रामणि श्रीमान् न्यायो नेतसमीरणः सहस्रमूर्तः विश्वात्मा सहस्राक्षसहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः असंवर्तको वर्णिदनिलोदरनिधरः सुप्रसादप्रसन्नात्मा विश्वसृग्विश्वभुग्विभुः
सत्कर्ता सत्कृत साधुर्जनुर्नारायणो नरः असंख्यो प्रमेयात्म विशिष्टशिष्टकृच्युचिः सिद्धार्थसिद्धसंकल्पसिद्धिदसिद्धिसाधनः वृषा हि वृषभो विष्णु विषपर्वा वृषोदरः वर्धनो वर्तमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूप शिवविष्टप्रकाशनः ओजस्तेजोद्युतिरप्रकाशात्मप्रतापनः ऋक्षस्पक्षाकरो मन्त्रचन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानुशशबिन्दुसरेश्वरः औषधं जगतस्येतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदाप्रभुः युगादिकृत्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रचरणान्तर्जित इष्टो विशिष्टशिष्टेष्ट चिकन्दीनोषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रतितप्राणप्राणदो वासवानजः अपानिधिर्दिष्टानः प्रमर्तप्रतिष्ठितः स्कन्दस्कन्धधरो दुर्यो वरादो वायवाहनः वासुदेव बृहद्भानुवादिदेव पुरन्दरः अशोकस्तारनस्तारशूरशूरजनेश्वरः अनुकूलसतावर्त पद्मनिपेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भशरीरभृत् महादरिद्रो विकृतात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमसमयोऽग्नो हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षिरो रोहितो मार्गो हेतुर्दामोदरः महीधरो महाभागो वेगवाङ्मिताशनः उद्भवक्षोभनो देव श्रीगर्भपरमेश्वरः करणं कारणं कर्ता विगर्तगहनो गुहः व्यवसायो व्यवस्थानसंस्थानस्थानदो ध्रुवः परद्विपरमस्पत्तस्तुष्टपुष्टशुभेक्षणः रामो विरामो विरतो मार्गो नेयो नयो नयः वीनशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुषप्राणप्राणदप्रणमो पृथो हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरदोक्षजः ऋतुसुदर्शनकालपरमेष्टिपरिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्तानुप्रमाणं बीजमव्ययम् अर्थो नर्तो महाकोशो महाभोगो महाधनः अनिर्विन्नस्तविस्तो भूर्धर्मयुक्तो महामकः नक्षत्रनेमिर्नक्षत्रिसमसमीहनः यज्ञयज्ञो महेजश्च क्रतुः शताङ्गतिः सर्वदर्शी निवृत्तात्मा सर्वज्ञानानमुत्तमः सुव्रतः सुमुखः सूक्ष्मः सुकोशः सुकरस्फूर्ति मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वपनस्वसो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सीरत्नगर्भो धनेश्वरः धर्मकृद्धर्मी सलक्षणमसलक्षणम् अविज्ञातसहस्रांशुर्विधातकृतलक्षणः गभीस्तनेमि सत्त्वस्तसिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवृषुगुरुः उत्तरो गोपितुर्गोप्लज्ञायगम्य पुरातनः शरीरभूतप्रद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो सोमपुरुचिपुरुषोत्तमः विनयो जय सत्यसन्धो दशारसात्वतां पतिः जीवो विनेता साक्षी मुकुन्दो मितविक्रमः अम्बो निद्रणन्तात्मा महोदिदशयोऽन्तकः अजो महास्वाभाव्यो जिता मित्रप्रमोदनः आनन्दो नन्दनो नन्दसत्यधर्मात्रविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपादस्त्रशाध्यक्षो महासिंहकृतान्तकृत महावराहो गोविन्दशुसेनकनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदस्वाङ्गोचितः कृष्णो धृतः सङ्कर्षणच्युतः वरुणो वारुणो विक्रः पुष्कराक्षो महामनः भगवान् भगहानन्दी वनमालिहलायुधः आदित्योश्चोतिरादित्य सरस्नर्कटिसत्तमः सुदान्वागन्धपरिशुद्धारुणो द्रविणप्रदः
सर्वदिग्भ्यासो वाचस्पतिर्नो निजः साम निर्वाणाम्बे सचुम्बिषुक् संज्ञाकृचाम शान्तो निष्ठा शान्तिपरायणम् शुभाङ्गसन्तिदशस्तकुमुदकुवलेशयः गोहितो गोपतिर्गोप्तृविषुभोक्सो वृषाप्रियः हनिवर्ती निवृत्तात्मा संसप्तवचेन नृचिवः श्रीवक्ष श्रीवास श्रीपति श्रीमतां वरः श्रीधर श्रीश श्रीनिवास श्रीनिधि श्रीभवानः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः स्वकृस्वाङ्गसदानन्दो नन्दर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिचिह्न संशयः उदीर्न सर्वतश्चक्षुरनीशशाश्वतस्थिरः भूषयो भूषणो भूतिरशोकशोकनाशनः अर्चुष्मान् अर्चितकुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरुधः प्रत्यम्नोमितविक्रमः कालनेमिनिः वीरशौरशूरजमेश्वरः त्रिलोकात्मा त्रिलोकेषु केशवकेशिः हरिः कामदेवः कामपालः कामीकान्तकृतागमः अनुज्य सर्वविष्णु वीरो दन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्म ब्रह्मविद्गणः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महतेजो महोरगः महाक्रतुर्महाजिह्वा महाजज्ञो महाहविः स्तव्यस्तवप्रियस्तोत्रं स्तुतस्तोतारणप्रियः पूर्णपूर्णहितः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेशाफलसुप्रतः वसुप्रतो वासुदेवो वसुर्वसुमनाहविः सद्गति सत्कृति सत्तः सद्भूति सत्परायणः शूरसेनो दुष्टेस्तसन्निवास्तयुषामुनः भूतावासो वासुदेवः सर्वासुनो नलः दर्पः दर्पदो दृप्तो दुर्धरोतापराजितः विश्वमूर्तिर्महामूर्तिदीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्तो सता मूर्तिसतारणः एकोनैकसवक्किं यत्यपदुमनुत्तमं लोकबन्धुलोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यो घृताशिरचलश्चलः अमानीमानदो मान्यो लोकस्वामी त्रिलोकधृत सुमेधा मेधजो धन्य सुत्यमेधाधराधरः तेजो वृषो धृतिधरः सर्वशस्त्रं वरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुः शत्रुवेदश्चिद्विधिकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गलोकसारङ्गसुतन्तुस्तन्तुवर्तनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दररत्ननाभसुलोचनः हर्को वाजसनशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्य सर्ववागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधिः कुमुदकुन्दरकुन्दपर्जन्यपावनो निलः अमृताशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभसुव्रतसिद्धः सत्यजिच्चत्रुतापनः यैग्रोधो दुम्बरस्वत्तः क्षणरातधनिसूदनः सहस्राक्षी सत्पजिह्वा सप्तैरः सत्पवाहनः अमूर्तिरणगोचिन्त्यो भक्त्याकृद्भक्त्यजासनः अनुबृहत्सस्थूलो गुणबृन्निर्गुणो महान् अद्भुतस्फटिकस्फास्तो प्रग्वांशवर्धनः